జై శ్రీరామండి ఇప్పుడు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ యోగంలోని ముప్పై ఒకటవ శ్లోకాన్ని నేర్చుకుందాం ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండు సార్లు చెప్తానండి మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి సర్వ సర్వ భూత భూత స్థితం స్థితం यो मां यो मां भजत्येकत्व भजत्येकत्व मास्थितः मास्थितः सर्वथा सर्वथा वर्तमानोऽपि वर्तमानोऽपि सयोगी सयोगी मयि मयि वर्तते वर्तते इदाजत्येकत्वम् आस्थितः आस्थितः भजत्येकत्वम् आस्थितः इक अपि अपि इति आ अण्डी आगुर्त् अपि इपड तो मल्ली सर्व सर्व भूत भूत स्थितम स्थितम सर्वभूत स्थितम सर्वभूत स्थितम।, स्थितम यो माम यो माम भजत्य एकत्व भजत्य एकत्व मा स्थितः मा स्थितः सर्वथा सर्वथा वर्तमानोऽपि वर्तमानोऽपि सयोगी सयोगी मयि मयि वर्तते वर्तते इप्णि श्लोकानि ఒక్కొక్క లైను నేను రెండు సార్లు చెప్తానండి ఇది కూడా మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి వ్యోమాం భజత్ భజతేకత్వమాస్థిత सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि स योगीमयि वर्तते स योगीमयि वर्तते इडु मि सर्वभूतस्थितं यो मां सर्वभूतस्थितं यो माम् भजत्येकत्वमास्थितः भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि संयोगीमयि वर्तते संयोगी मयि वर्तते ఇప్పుడు ఈ శ్లోకాన్ని నేను ఇరవై ఒకసారి చెప్తానండి మీరు కూడా నాతో పాటు చెప్పండి భజతేథిర్వథ వర్తమానోపి సయోగీమై వర్తతే सर्वभूतस्थितं वो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते सर्वभूतस्थितं व्यो मां भजत्येकत्वमास्थितः यि वर्तते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि सयोगीमयि वर्तते सर्वभूतस्थितं व्यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते सर्वभूतस्थितं वो मां भजत्येकत्वमास्थितः सर्वथा यि वर्तते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगीमयि वर्तते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः योगी मयि वर्तते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा मयि वर्तते सर्वभूतस्थितं यो व्योमां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि मयि वर्तते सर्वभूतस्थितं यो माम् भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि संयोगीमयि वर्तते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि संयोगीमयि वर्तते सर्वभूतस्थितं वो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते सर्वभूतस्थितं वो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि सयोगी योगी वर्तते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि सयोगी योगी वर्तते सर्वभूतस्थितं यो भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि संयोगीमयि वर्तते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि संयोगीमयि वर्तते सर्वभूतस्थितं वो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते सर्वभूतस्थितं वो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि सयोगी योगीमयि वर्तते सर्वभूतस्थितं व्यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि संयोगीमयि वर्तते सर्वभूतस्थितं वो मां भजत्येकत्वमास्थितः యో వర్త ఇప్పటి వరకు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ యుగంలోని ముప్పై ఒకటవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి ముప్పై రెండవ శ్లోకంతో మళ్ళీ కలుద్దాం జై శ్రీరామ్ कृष्ण कृष्ण हरे हरे